श्री पंचमुखी हनुमत कवच श्री पार्वत्युवाच सदाशिववरस्वामी ज्ञानद प्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत् साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम्। श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं कथं वाच्यं हनुमतः कवचं कल्पपादपम् स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहम् गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी अत एव महेशानि नो वाच्यं कवचं प्रिये। श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहम् गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमम् मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद दशाविद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मन्त्रा येन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहम् स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं। श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगतीतले पठन्ति पाठयिष्यन्ति विप्रद्वेषपराः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित् तत्तु
भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसंप्रदाय शुद्धानां दीक्षा मंत्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशि यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्री शनैश्चर स्तोत्र विनियोगः ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत् साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम् श्रीशिव उवाच देवेशि दीर्घनयने दीक्षा दीप्तकलेवरे
मां पृच्छसि वरारोहे न कस्यापि मयोदितं कथं वाच्यं हनुमतः कवचं कल्पपादपं स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहं गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी अत एव महेशानि नो वाच्यं कवचं प्रिये श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहं गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमं मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद दशाविद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मन्त्रा येन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहं स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याताः विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगतीतले पठन्ति पाठयिष्यन्ति विप्रद्वेषपरः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित् तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात्
तदा पापं महत्तव तस्माद्विचार्य देवेशि यदि कारिणमम्बिके वक्तव्यमनात्र संदेहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत्। श्री शनैश्चर स्तोत्र विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस् तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस् तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस् तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रों तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय। इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत्। साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम्। श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं। कथं वाच्यं हनुमतः कवचं कल्पपादपम् स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहम् गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी। अत एव महेशानि नो वाच्यं कवचं प्रिये। श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगति तले स्वं वदान्यावधिः प्राण
नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहम् गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमम् मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद। दशा विद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मन्त्रा येन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेम यान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहम् स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं। श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतम् कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगति तले पठन्ति पाठयिष्यन्ति विप्रद्वेषपराः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यन्मया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित्तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशी यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ओम अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच
कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय। इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत्। साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम्। श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं। कथं वाच्यं हनुमतः कवचं कल्पपादपम् स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहम् गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी। अत एव महेशानि नो वाच्यं कवचं प्रिये। श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा। मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहम्। गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमम् मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद। दशा विद्याविशेषेण षोडशी मन्त्रनायिकाः
दक्षिणामूर्ति संज्ञान्यो मंत्रराजो धरापते सहस्त्रार्जुन कस्यापि मंत्रायेन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहं स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं। श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगति तले पठन्ति पाठयिष्यन्ति विप्रद्वेषपरः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यन्मया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित् तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशी यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ओम अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र
सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रों तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत् साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम्। श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं कथं वाच्यं हनुमतः कवचं कल्पपादपं स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहं गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी अत एव महेशानि नो वाच्यं कवचं प्रिये। श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहं गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमं मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद दशा विद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मंत्रा येन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहं स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं। श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं
कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगति तले पठन्ति पाठयिष्यन्ति विप्रद्वेषपरः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित् तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशी यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ओम अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरानरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्
गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रों तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय। इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत्। साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम्। श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं। कथं वाच्यं हनुमतः कवचं कल्पपादपम् स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहम्। गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी। अत एव महेशानि नो वाच्यं कवचं प्रिये। श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा। मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहम्। गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमम् मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद। दशा विद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते। सहस्रार्जुन कस्यापि मन्त्रा येन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः। किं बहुक्तेन गिरिश प्रेम यान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहम्। स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं। श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव। परं तु गिरिजेतुभ्यं कथ्यते शृणु साम्प्रतं। कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः। वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः। गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले। ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित्
मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगति तले पठन्ति पाठयिष्यन्ति विप्रद्वेषपराः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित्तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशि यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ओम अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः
पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति।